श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकि रामायणं बालकांडं 53 सर्गः। एवमुक्ता वसिष्ठेन शबला शत्रुसूदन विदधे कामधुक्कामान् यस्य यस्येप्सितं यथा इक्षुन्मधुंस्तथा लाजान् मैरेयांश्च वरासवान् पानानि च महार्हाणि भक्ष्यांश्चोच्चावचानपि उष्णाढ्यस्योदनस्यात्र राशयः पर्वतोपमा मृष्टान्यन्नानि सूपांश्च दधिकुल्यास्तथैव च नानास्वादुरसानां च खाण्डवानां तथैव च भोजनानि सुपूर्णानि गौडानि च सहस्रशः सर्वमासीत् सुसन्तुष्टं हृष्टपुष्टजनायुतं विश्वामित्रबलं राम वसिष्ठेन सुतर्पितं विश्वामित्रो हि राजर्षिः हृष्टपुष्टस्तदाभवत् शान्तः पुरवरो राजा सब्राह्मण पुरोहितः सामात्यो मन्त्रिसहितः सभृत्यः पूजितस्तदा युक्तः परमहर्षेण वसिष्ठमिदमब्रवीत् पूजितोऽहं त्वया ब्रह्मन् पूजार्हेण सुसत्कृतः श्रूयताम् अभिधास्यामि वाक्यं वाक्यविशारद गवां शतसहस्रेण दीयतां शबला मम रत्नं हि भगवन्नेतत् रत्नहारी च पार्थिवः तस्मान्मे शबलां देहि ममैषा धर्मतो द्विज एवमुक्तस्तु भगवान् वसिष्ठो मुनिपुङ्गवः विश्वामित्रेण धर्मात्मा प्रत्युवाच महीपतिं नाहं शतसहस्रेण नापि कोटिशतैर्गवां राजन् दास्यामि शबलां राशिभिरजतस्य वा न परित्यागमर्हेयं मत्सकाशादरिन्दम शाश्वती शबला मह्यं कीर्तिरात्मवतो यथा अस्यां हव्यं च कव्यं च प्राणयात्रा तथैव च आयत्तम् अग्निहोत्रं च बलिर्होमस्तथैव च स्वाहाकारवषट्कारौ विद्याश्च विविधास्तथा आयत्तमत्र राजर्षे सर्वमेतन्न संशयः सर्वस्वमेतत् सत्येन मम तुष्टिकरी तथा कारणैर्बहुभिराजन् दास्ये शबलां तव वसिष्ठेनैव मुक्तस्तु विश्वामित्रो ब्रवीत्तदा संरब्धकर्मत्यर्थं वाक्यं वाक्यविशारदः हैरण्यकक्षग्रैवेयान् सुवर्णाङ्कुशभूषितान् ददामि कुञ्जराणां ते सहस्राणि 14 हैरण्यानां रथानां च श्वेताश्वानां चतुर्युजां ददामि ते शतान्यष्टौ किङ्किणीकविभूषितान् हयानां देश
वैशजातानां कुलजानां महौजसां सहस्रमेकं दश च ददामि तव सुव्रत नानावर्णविभक्तानां वयस्थानां तथैव च ददाम्येकां गवां कोटिं शबलादीयतां मम यावद्दिच्छसि रत्नानि हिरण्यं वा द्विजोत्तम तावद्ददामि ते सर्वं दीयतां शबला मम एवमुक्तस्तु भगवान् विश्वामित्रेण धीमता न दास्यामीति शबलां प्राह राजन् कथञ्चन एतदेव हि मे रत्नम् एतदेव हि मे धनम् एतदेव हि सर्वस्वम् एतदेव हि जीवितम् दर्शश्च पौर्णमासश्च यज्ञाश्चैवाप्तदक्षिणा एतदेव हि मे राजन् विविधाश्च क्रियास्तथा अतो मूलाः क्रियाः सर्वा मम राजन्न संशयः बहुना किं प्रलापेन न दास्ये कामदोहिनीम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 53 सर्गः।